अथ श्री विष्णु सहस्रनाम स्तोत्रम्। ओम नमो भगवते वासुदेवाय। ओम विश्वम विष्णुर्वषट्कारो भूत भवय भवत् प्रभुः भूतकृत् भूत प्रभावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी शत्रुघ्नोऽक्षर एव च योगो योगविदां नेदा प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूतादिर्निरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभुः शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमर प्रभुः विश्वकर्मा मनुस्पष्टा सविष्ठस्थविरुद्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतरदनः प्रभूतस्त्रिगुब्धाम पवित्रं मंगलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमोद्रादर्श कृतघ्नकृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः असंवत्सरो व्याल प्रत्ययः सर्वदर्शनः अज सर्वेश्वरः सिद्ध सिद्धि सर्वादिरच्युतः वृषगभिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वस्मना सत्यसमात्मा समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मावशाकृतिः रुद्रो बहुशिरा बभ्रुर्ष्वयो निषजिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महात्पाः सर्वगः सर्वविद्भानिर्विश्वक्षेनोजनार्दनः वेदो वेदपदिव्याङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दष्टश्चतुर्भुजः प्राजुष्टिर्भोजनं भुक्ता सहिष्णुर्जगदाजिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रपावनप्रांशो रमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यसदा योगी विरहः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्माद्युतिः अनिर्देश श्रीमानमेयात्मा महातृतु महेश्वासो मही भरता श्रीनिवासतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरिचिरदमनोहंस सुपर्णो भुजगुत्तमः हिरण्यनाभसुत्पाः पद्मनाभ प्रजापतिः अमृत्यो सर्वदक्ष्म्यः सन्दादा सन्निमांसिरः अजोधर्मशरस्ताश्चाश्रुतात्माश्रुरारिः गुरुगुरुर्तमो धाम सत्यसत्यपराक्रमः निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारदीः अग्रनिर्गामणिः श्रीमान्नयो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रवर्धनः असंवर्तको वह्निरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वविभुः सत्कर्ता सत्कृतः सादृजह्नरनारायणो नरः असङ्ख्ययो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थसिद्धिसङ्कल्पः सिद्धितः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मे महेन्द्रो वसुदो वसुः नैकरूपो वृद्रूपशिपिविष्टप्रकाशनः ओजस्तेजोद्युतिदरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाखरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुषबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनोदलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावृतो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्ट सखण्डे नशोर्षः क्रोधः क्रोधकुत्करता विश्वबाहुर्महीधरः अच्युतप्रजप्राणप्राणदो वासवानुजः अपां निजतिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दसो धुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुरादिदेवपुरन्दरः अशोकस्तारणस्तारः शूरशौरिजनेश्वरः अनुकूलशतावर्ता पद्मे पद्मनिवेक्षणः पद्मनाभो रमिन्दाक्ष पद्मगर्भशरीरभृत् महर्द्यर्दो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरो रोहितो मार्गो हेतुदामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनुगुहः व्यवसायव्यवस्थानसंस्थानस्थानदुद्रुवः परर्धे परमस्पष्ट सुष्ट पुष्ट सुपेक्षणः रामो विराम विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां सृष्टो धर्मो धर्मवदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवप्रदुः
हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्दक्षजः ऋतुसदर्शन काल परमिष्ठी परिग्रह उग्र संबत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार स्थावर स्थाणु प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महादन अनिर्विण्णस्तविष्ठो भूर्धर्मयूपो महामखः नक्षत्र नेमि नक्षत्रे हम क्षाम समीहनः यज्ञ यज्ञो महे जष्ट क्रतु सत्रहतां गतिः सर्वदर्शि मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रत सुमुख सूक्ष्म सुघोष सुकुदस्रद मनोहरोजित क्रोधो वीरबाहुर्विदारणः स्वापन स्पवशो व्यापी नैकात्मानेककर्मकृत् वत्सरो वत्सलो वत्सीरत्नगर्भोधनेश्वरः धर्मकुद्धर्मकुद्धर्मी सदसत्तरमक्षरम् अविज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गभस्तनेमि सत्त्वस्थास्मो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवहृद्गुरुः उत्तरगोपतिर्गुप्ता ग्लानगम्यप्रादनः शरीरभूतप्रत्योक्ता कवीन्द्रो भुरिदक्षिणः सोमपोमृतः सोमः पुरुषोत्तमः विनयोदय सत्यसन्धो दाशरः सात्वदाम्पतिः जीवोऽभिनेता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदिदिशयुन्तकः अजो महारस्वाभाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतघ्नो मेदिनीपतिः त्रिपदस्त्रिजाध्यक्षो महाशृङ्गो कृतान्तकृत् महावरा गोविन्द सुषेण कनकाङ्गदिः गुह्यो गभीर गहनो गुप्तश्च कृगदाधरः वेदः स्वाङ्गजतो कृष्णो दृढहङ्कर्षणच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् मगः नन्दीवनमालिहलायुधः आदित्यो ज्योतिरादित्यः षष्ठिरुगतिसत्तमः सदन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृक्सर्वदृक्व्यासो वाचस्पतिरयोनिजः त्रिसामस्सामकस्साम निर्वाणं वेषदं विषग् संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणः शुवाङ्गश्शान्तिदस्रष्टा कुमुदः कोलेशयः गोहितो गोपतिर्गुप्ता वृषभाक्षोषप्रियः अनिवर्ति निवृत्तात्मा संक्षिप्ता अक्षयं कृच्छिभः श्रीवत्सवक्षाः श्रीवाश श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीभुवानः श्रीधरः श्रीकरः श्रेयः श्रीमल्लोकात्रयाश्रयः स्वक्षश्वङ्गशतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीरणः सर्वतश्चक्षुरणीसः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो वितविक्रमः कालिनिमिनिः वीरः शौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशयहारिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देश्य पूर्वविष्णोर्वीरो ननन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकद्ब्रह्म ब्रह्मब्रह्मविवर्धनः ब्रह्मविद्ब्रह्मणो ब्रह्मी ब्रह्मकदुब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाभिः स्तव्यः स्तवप्रियस्तोत्रं स्तुतिसोतारणप्रियः पूर्णः पुरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरो वसुमनाहविः सद्गति सत्कृते सत्ता सद्भूति सत्परायणः शूरसेनुजश्रेष्ठ सन्निवाससुयामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धुरो धावराजितः विश्वमूर्तिर्महामूर्तिदीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एकोनेकसवः कं किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णहिमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमः शून्यो तथा क्षीरचलश्चलः अमानीमानदो मन्यो लोकस्वामिति लोकधृक् सुमेधा मेधजो दन्यः सत्यमेधाधराधरः तेजो वृषो दुजिधरः शर्वशस्त्रप्रदाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गोविदाग्रजः तदुर्मोत्यचतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः तदुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरारिः शुभाङ्गो लोकसारङ्ग सदन्तस्तन्तुवर्धन इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सन्दो रत्नाभो सुलोचनः अर्गो वाजसनुशृङ्गी जयन्तः सर्वविद्यै सुवर्णबिन्दुरक्षभ्य सर्ववागीश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्योपावनो निलः अमृतांशो मृतपपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः शिद्ध शत्रुजच्छत्रुरापनः न्यगरोधोदम्बरोश्वत्तश्चाणूरन्तरंशूदनः शास्त्रार्तिसप्तजिप्प सप्तेदा सप्तवाहन अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृतस्थूलो गणभिन्नर्गुणो महान् अद्रुतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः
भारभृत कथितो योगी योगीश सर्व कामदः आश्रम श्रमण क्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमयितादमः अपराजितः सर्वसोहो नियंता नियमोयमः सत्वान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियाहोरः प्रियगुप्रीतिवर्धनः व्यायसगतिर् ज्योतिषरुचिर्हुतभुग् विभुः रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हुतभुद्भुक्ता सुखदो अनेकजुग्रदः अनिर्विण्य सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनमा कपिलः कपिरव्ययः स्वस्तिः स्वस्ति कृत्स्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरौद्रः कुण्डले चक्रे विक्रमूर्जितशासनः शब्दादिकः शब्दशः शिशिरः सर्वरीकरः अक्रूरप्येशलो दक्षो दक्षिणाक्षमिणाम्बरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःसुप्तनाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्री च मन्दिर्वयापः चतुरस्त्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भुर्भो लक्ष्मी सुवीरो चिराङ्गदः जननो जनधन्मादिर्भीमो भीमपराक्रमः आधार निलयो धाता पुष्पा सप्रजाग्रह ऊर्ध्वगः सत्पदाचारः प्राणदः प्रणवप्रणः प्रमाणं प्राणनिलयः प्राणजीवनः तत्त्वं तत्त्वदेकात्मा जन्ममृत्युजरादिकः भूर्भुवः सर्वस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञमृद्यज्ञकृद्यज्ञ यज्ञमुख्यज्ञसाधन यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनिस्वयं जातो वैखानः सामगायन देवकी नन्दनः स्रष्टा कृतिशः पावनाशन शङ्खवृन्दन्दकी चक्रे शार्कनन्दवागदाधर रथाङ्गप्पाणिरक्षोभ्यः सर्वप्रहरणायुध सर्वप्रहरणायुधोम् नम इति वनमालिकदिश्यार्गी शङ्खी चक्रे च नन्दकी श्रीमन्नारायणो विष्णो वासुदेवोऽभिरक्षतु। ओम तत्सदिति श्री महाभारते शतसहस्त्र्यां संहितायां वैयासिक्यां अनुशासनिके पर्वणि भीष्मयुधिष्ठिर संवादे श्री विष्णुवर्धिभ्य सहस्रनाम स्तोत्रम् ओम।